कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अध्येन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं चकारः पूर्वरूपम् अकार मध्यमरूपम् अनुस्वारच्छान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सद्मुखिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचिद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं गदं च वरदं हस्तैर्बिभ्राणं घोषगध्वजम् रक्तं लम्बोदरं स्फोर्पकर्णकं रक्तभाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारुणमच्युतम् आविर्भूतं च सृष्ट्याद्यौ प्रकृतैः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो गातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतदर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापाक्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयज्ञानो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्यामधेयं यो योधिमोहाद्यास्यति स पापीयान् भवति सहस्रावर्तनाद्यम्यं काममतीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाण्मी भवति चतुर्ध्या मनस्सं जपति स विद्यावान् भवति इदधर्मणवाक्यम् ब्रह्माद्यावरणं विद्यान्नभिषेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्धर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणां सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानाद्यं प्रतिमासन्निधौ वायत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवयात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषदे ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम्
सङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कं नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरण्यमभयप्रदं कमण्डलवक्षसूत्राणि